पञ्चाननतनोद्भूतान् पञ्चाक्षरमनोपमान् पञ्चसूत्रकृतो वन्दे पञ्चाचार्यान् जगद्गुरून्। विश्वेशलिङ्गसम्भूतं विश्वविद्याविबोधकं विश्ववन्द्यं सदा वन्दे विश्वाराध्यं जगद्गुरुम्। अथ श्रीरुद्राध्यायः। श्रीरुद्राध्यायेन महाभिषेकः। अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप्-छन्दः। अघोरऋषिः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता। अग्निः क्रतुचरमायामिष्टिकायाग्नि शतरुद्रीयजपाभिषेकयोर्विनियोगः। सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता। एका गायत्री छन्दः। तिस्रोऽनुष्टुभस्तिस्रः। पङ्क्तयः सप्तानुष्टुभो द्वे जगत्यौ। श्रीपरमेष्ठी ऋषिः श्रीपरमेश्वरप्रीत्यर्थे शतरुद्रीयजपेऽभिषेके च विनियोगः। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः। दर्शपूर्णमासात्मने तर्जनीभ्यां नमः। चातुर्मास्यात्मने मध्यमाभ्यां नमः। निरूढपशुबन्धात्मने अनामिकाभ्यां नमः। ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः। सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः। ॐ अग्निहोत्रात्मने हृदयाय नमः। दर्शपूर्णमासात्मने शिरसे स्वाहा। चातुर्मास्यात्मने शिखायै वषठं। निरूढपशुबन्धात्मने कवचाय हुं। ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषठं। सर्वकृत्वात्मने अस्त्राय पठम्। भूर्भुवस्सुवरोमिति दिग्बन्धः। अथ ध्यानम्। आपातालनभस्थलान्तभुवनब्रह्माण्डमाविस्फुरत्। ज्योतिस्फाटिकलिङ्गमौळिविलसत्पूर्णेन्दुवान्तामृतैः। अस्तोकाप्लुतमेकवारमनिशं रुद्रानुवाकाञ्जपन्। ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेच्छिवम्। ब्रह्माण्डव्याप्तदेहावसितहिमरुचा भासमाना भुजङ्गैः। कण्ठेः कालाकपर्दाकलितशशिकलाश्चण्डकोदण्डहस्ताः। त्रक्षा रुद्राक्षभूषाः सुललितविभवाः शाम्भवा मूर्तिभेदाः। रुद्रा श्रीरुद्रसूक्तः प्रकटितविभवा नः प्रयच्छन्तु सौख्यम्। शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकं शुद्धं पूर्णचिदानन्दं सदाशिवमहं भजे। हरः ॐ नमस्ते रुद्रमन्यवउतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषुः शिवतमा शिवं बभूवते धनुः। शिवा शरव्या यातवतया नो रुद्रमृडयम्। याते रुद्रशिवा तनूरघोरा पापकाशिनीम्। तया नस्तनुवा शन्तमया गिरिशन्ताभिचाकशीः।
यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरु माहि गुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसे यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतम् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषकम् अहेग्ं च सर्वान् जम्बयन् सर्वाश्च यातु धान्यहम् असव्यस्ताम्रो अरुणमुत बभ्रुः सुमङ्गलहम् एचेमागुं रुद्रा अभितो दिक्षुम् श्रिताः सहस्रशो वैशागुं हेडयेमहे असव्यो वसर्पते नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यहम् उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये यस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोर्जां याश्च ते हस्त इषवः पराता भगवो वपम् अवतत्य धनुस्त्वग्ं सहस्राक्षशतेषु धेम् निशीर्य शल्यानां मुखा शिवो नः सुमना भवम् विज्जं धनुः कपर्दिनो विशल्यो बाणवाग्मुतम् अनेशन्नशेषव आभुरस्य निषङ्गधिः या ते हेतिर्मेडुष्ठमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजम् नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो ययिषुधिस्तवारे अस्मिन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरुषाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हरः ॐ अग्नाविष्णु सजोषसेम वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानः च मे व्यानश्च मे सुश्च मे चित्तञ्च मे आदितञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थानि च मे परोग्ंषि च मे शरीराणि च मे इति प्रथमोऽनुवाकः। ॐ नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमः रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। ॐ ज्येष्ठं च म आधिपत्यं च मे मन्नुश्च मे भामश्च मे मश्च मे म्भश्च मे
जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे रुद्धं च मे रुद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुगं च मे सुपतं च मे रुद्धं च मारुद्धिश्च मे क्लृप्तं च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे इति द्वितीयोऽनुवाकः। ॐ नमः सहमानाय निर्व्याधिन अव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो नीचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिगाग्ंसद्भ्यो मुष्णतां पतये नमो नमोऽसिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वानिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमायच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽश्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः। ॐ शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविञ्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मारुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे अनमित्रञ्च मे अभयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुधिनञ्च मे इति तृतीयोऽनुवाकः। ॐ नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्सृगंहतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपतिभ्यश्च वो नमः। ॐ ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्दिश्च मे सपितिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च मा औद्भिद्यञ्च मे
रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे अक्षितिश्च मे कुयवाश्च मे अन्नञ्च मे क्षुश्च मे बृहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे अणवश्च मे श्यामाकाश्च मे निवाराश्च मे इति चतुर्थोऽनुवाकः। ॐ नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीडुष्ठमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्र्याय च शीभ्याय च नमो ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च ॐ अश्वा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यशश्च मे शीशञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च म आपश्च मे विरुधश्च मे ओषधयश्च मे कृष्टपच्यञ्च मे अकृष्टपच्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे इति पञ्चमोऽनुवाकः। ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुध्नियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः ऊर्वर्याय च खल्याय च नमः श्लोक्याय च वस्वन्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च ॐ अग्निश्च मा इन्द्रश्च मे सोमश्च मा इन्द्रश्च मे सविता च मा इन्द्रश्च मे सरस्वती च मा इन्द्रश्च मे पूषा च मा इन्द्रश्च मे बृहस्पतिश्च मा इन्द्रश्च मे मित्रश्च मा इन्द्रश्च मे वरुणश्च मा इन्द्रश्च मे त्वष्टा च मा इन्द्रश्च मे धाता च मा इन्द्रश्च मे विष्णुश्च मा इन्द्रश्च मे अश्विनौ च मा इन्द्रश्च मे मरुतश्च मा इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मा इन्द्रश्च मे अन्तरिक्षं च मा इन्द्रश्च मे द्यौश्च मा इन्द्रश्च मे दिशश्च मा इन्द्रश्च मे मूर्धा च मा इन्द्रश्च मे प्रजापतिश्च मा इन्द्रश्च मे इति षष्ठोऽनुवाकः। ॐ नमो दुन्दुभ्याय च हनन्याय च
नमो दृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुमधिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम इद्ध्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च ॐ अगुंसुश्च मे रश्मिश्च मे यदाभ्यश्च मे अधिपतिश्च माम् उपागुंसुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च माम् आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च माम् आग्रेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च माम् ऋतुग्रहाश्च मे अतिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हारियोजनश्च मे इति सप्तमोऽनुवाकः। ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च तारकाय च नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय चालाद्याय च नमः शष्फ्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च ॐ युध्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्णियाश्च मे सृचश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च मे उपरवाश्च मे अधिश्रवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृच्छ म आधवनीयश्च म आग्नेयद्रञ्च मे हविर्धानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे अवभृतश्च मे स्वगाकारश्च मे इत्यष्टमोऽनुवाकः। ॐ नम हिरण्याय च प्रपथ्याय च नमः किंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गौहरेष्ठाय च नमो हृदयाय च निवेष्प्याय च नमः पाग्ंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमो ऊर्वर्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपगुरमाणाय चाभिघ्नते च नमः आख्यदते च प्रख्यदते च नमो वक्किरिकेभ्यो देवानाग्हृदयेभ्यो नमो विक्षीणकेभ्यो देवानाग्हृदयेभ्यो
नमो विचिन्वत्केभ्यो देवानाग्निहृदयेभ्यो नम आनिर्हतेभ्यो देवानाग्निहृदयेभ्यो नम आमिवत्केभ्यः देवानाग्निहृदयेभ्यः। ॐ अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे शक्वरिरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तां ऋक्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मम ऋतुश्च मे व्रतञ्च मे अहोरात्रयोर्वृष्ट्या बृहद्रतन्तरे च मे यज्ञेन कल्पेताम् इति नवमोऽनुवाकः। ॐ द्रापेऽन्धसस्पते दरिद्रं नीललोहितम् येषां पुरुषाणामेषां पशूनां माभेर्मारो मे येषां किञ्चनाममतम् या ते रुद्रशिवा तनुः शिवा विश्वाह भेषजीं शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते यश्चञ्च योश्च मनुरायजे पिता तदस्याम तव रुद्रप्रणीतौ मानो महन्तमुत मानो अर्भकं मानवुक्षन्तमुत मानवुक्षितम् मानो वदेः पितरं मोत मातरं प्रियामानस्तनवः रुद्ररीरिषः मानस्तोके तनये मान आयुषे मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीरविष्मन्तो नमसा विधेमते आरात्ते गोघ्नमुत पुरुषग्ने क्षयद्वीराय सुम्नमस्मेते यस्तुम् रक्षा च नो अधि च देव बृहदा च नः शर्म यच्च द्विबर्हाहम् स्तुहि श्रुतं गर्तसदं युवानं मृगन्न भीममुपहत्तुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोऽहम् अवस्थिरा मगवद्भ्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडयम् मेडुष्ठम शिवतम शिवो नः सुमना भवम् परमे वृक्ष आयुधं निधाय कृत्युं वसान आचर पिनाकं बिभ्रदागहिं विकिरितविलोहित नमस्ते यस्तु भगवः यास्ते सहस्रगृहेतयोन्यमस्मिन्निवपन्तु ताः सहस्राणि सहस्रदा बाहुस्तव हेतयः तासामीशानो भगवः पराचीनां मुखाकृतिम् ॐ गर्भाश्च मे वत्साश्च मे त्रवीश्च मे त्रवी च मे दित्यवाट्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाट्च मे तुर्यौही च मे षष्ठवाच्च मे षष्ठौही च म उक्षा च मे वशा च म ऋषभश्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताग्निं श्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् इति दशमोऽनुवाकः। ॐ सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषाग्ं सहस्रयोजनेव धन्मानि तन्मसेम् अस्मिन् महत्तर्णवेऽन्तरिक्षे भवा अधिं तेषाग्ं सहस्रयोजनेव धन्मानि तन्मसेम्
नीलग्रीवास्यतिकण्ठा शर्वा अधक्षमाचराः तेषाग्ं सहस्रयोजनेव धन्मानि तन्वसीं नीलग्रीवास्यतिकण्ठा दिवग्ं रुद्रा उपसृताः तेषाग्ं सहस्रयोजनेव धन्मानि तन्वसीं ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः तेषाग्ं सहस्रयोजनेव धन्मानि तन्वसीं ये भूतानामधिपतयो विशिखासः कवर्धिनः तेषाग्ं सहस्रयोजनेव धन्मानि तन्वसीं ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषाग्ं सहस्रयोजनेव धन्मानि तन्वसीं ये पथां पथि रक्षय ऐलबृहदायव्युधः तेषाग्ं सहस्रयोजनेव धन्मानि तन्वसीं ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणः तेषाग्ं सहस्रयोजनेव धन्मानि तन्वसीं य एतावन्तश्च भूयाग्ंसश्च दिशो रुद्रावितस्तिरे तेषाग्ं सहस्रयोजनेव धन्मानि तन्वसीं नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं द्विष्मो यच्छनो द्वेष्टितं मोजम्बे दधामि ॐ एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मां एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च माम् एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धा च व्यस्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इत्येकादशोऽनुवाकः ॐ इडादेवहुर्मनुर्यज्ञनिर्बृहस्पतिरुक्थामदाने शगुंसे षद्विश्वे देवा सूक्तवाचः पृथिवी मातर्मा माहि गुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः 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 इति चमकाध्यायेन महाभिषेकः पुरुषसूक्तेन महाभिषेकः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादं स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानः यदन्येनातिरोहते एतावानस्य महिमाम् अतो ज्यायाग्ंश्च पूरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्व उदयत्पुरुषः पादोश्चेह भवात् पुनः
ततो विश्वं व्यक्रामतं सासनानसने अभिं तस्माद्विराडजायतं विराजो अधिपूरुषः स जातो अत्यरिच्यतं पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्मतं वसन्तो अस्यासिदाज्यं ग्रीष्मयुध्मश्शरद्धविः सप्तास्यासन् परिधयः त्रिस्सप्तः समिधः कृताः देवा यद्यज्जं तन्वानाः अवज्ञन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन्नां पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वभूतः संभृतं वृषदाज्यं पशुंस्ताग्ंश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतः रुचः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कदिधा व्यकल्पयन् मुखं किमश्यकौ बाहो कौ रूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहोराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्याग्ं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोर्द्यौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकाग्न् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्भ्यः सम्भूतपृथिवैरसाच्च विश्वकर्मणः समवर्तताधिं तस्य त्वष्टा विदद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यत्स्वैवं ब्राह्मणो विद्यातं तस्य देवा असन्मशे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण
सर्वं मनुष्याणाम् ॐ तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्दिका दुभेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। यद्यत् श्रीभवानी शङ्करार्पणमस्तु। अनेन रुद्राभिषेकेण इष्टलिङ्गदेवता प्राणलिङ्गदेवता भावलिङ्गदेवता भगवान् विश्वाराध्यो प्रियतां प्रियतां प्रियताम्। ॐ शान्तिः शान्तिः शान्तिः। ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभसितसुशोभितलिङ्गम् जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। देवमुनिप्रवरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गम् रावणदर्पनिवारकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। शुद्धसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गम् सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। दक्षकुयज्ञविनाशकलिङ्गं कनकमहामणिभूषितलिङ्गम् फणिपतिवेष्टितशोभितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। देवगणावलिसेवितलिङ्गं भावविवर्धनकारणलिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। अष्टदलैपरिवेष्टितलिङ्गं सर्वसमोद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसमार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम्। लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं
त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनम् प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् ॐ शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कपर्दिने नमः। ॐ नीललोहिताय नमः। ॐ शङ्कराय नमः। ॐ शूलपाणये नमः। ॐ खट्वाङ्गिने नमः। ॐ विष्णुवल्लभाय नमः। ॐ शिपिविष्टाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भवाय नमः। ॐ शर्वाय नमः। ॐ त्रिलोकेशाय नमः। ॐ शितिकण्ठाय नमः। ॐ शिवाप्रियाय नमः। ॐ उग्राय नमः। ॐ कपालिने नमः। ॐ कामारये नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ कालकालाय नमः। ॐ कृपानिधये नमः। ॐ भीमाय नमः। ॐ परशुहस्ताय नमः। ॐ मृगपाणये नमः। ॐ जटाधराय नमः। ॐ कैलासवासिने नमः। ॐ कवचिने नमः। ॐ कठोराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ वृषाङ्काय नमः। ॐ वृषभारूढाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ सामप्रियाय नमः। ॐ स्वरमयाय नमः। ॐ त्रिमूर्तये नमः। ॐ अजनीश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ हविषे नमः। ॐ यज्ञपतये नमः। ॐ सोमाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ गणनाथाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्धर्षाय नमः। ॐ गिरीशाय नमः। ॐ गिरिशाय नमः। ॐ अनघाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भर्गाय नमः। ॐ गिरिधन्वने नमः। ॐ गिरिप्रियाय नमः। ॐ कृत्तिवाससे नमः। ॐ पुरारातये नमः। ॐ भगवते नमः। ॐ प्रमताधिपाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सूक्ष्मतनवे नमः। ॐ जगद्रूपिणे नमः। ॐ जगद्गुरवे नमः। ॐ व्योमकेशाय नमः। ॐ महासेनजनकाय नमः। ॐ चारुविक्रमाय नमः। ॐ रुद्राय नमः। ॐ भूतपतये नमः। ॐ स्थाणवे नमः। ॐ महिर्बुद्न्याय नमः। ॐ दिगम्बराय नमः। ॐ अष्टमूर्तये नमः। ॐ अनेकात्मने नमः। ॐ सात्विकाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ खण्डपरशवे नमः। ॐ अजाय नमः। ॐ पाशविमोचकाय नमः। ॐ मृडाय नमः। ॐ पशुपतये नमः। ॐ देवाय नमः।
ಓಂ ಮಹಾದೇವಾಯ ನಮಃ. ಓಂ ಅವ್ಯಯಾಯ ನಮಃ. ಓಂ ಪರಾಯ ನಮಃ. ಓಂ ಪೂಷದಂತಭಿದೇ ನಮಃ. ಓಂ ಅವ್ಯಗ್ರಾಯ ನಮಃ. ಓಂ ದಕ್ಷಾಧ್ವರಹರಾಯ ನಮಃ. ಓಂ ಹರಾಯ ನಮಃ. ಓಂ ಭಗನೇತ್ರಹೃತೆ ನಮಃ. ಓಂ ಅವ್ಯಕ್ತಾಯ ನಮಃ. ಓಂ ಸಹಸ್ರಾಕ್ಷಾಯ ನಮಃ. ಓಂ ಸಹಸ್ರಪಾದೇ ನಮಃ. ಓಂ ಅಪವರ್ಗಪ್ರದಾಯ ನಮಃ. ಓಂ ಅನಂತಾಯ ನಮಃ. ಓಂ ತಾರಕಾಯ ನಮಃ. ಓಂ ಪರಮೇಶ್ವರಾಯ ನಮಃ. ಇತಿ ಶ್ರೀ ಶಿವಾಷ್ಟೋತ್ತರಶತನಾಮಾವಲಿಃ. विश्वाराध्याय मङ्गलं शिव विश्वैकपालाय मङ्गलम्. श्री विश्वाराध्याय मङ्गलं शिव विश्वैकपालाय मङ्गलम्. विश्वेशजाताय विश्वादिबीजाय विश्वेशजाताय विश्वादिबीजाय श्री विश्ववन्द्याय मङ्गलं शिव विश्वैकपालाय मङ्गलम्. शिव विश्वैकपालाय मङ्गलम्. श्री विश्वाराध्याय मङ्गलं शिव विश्वैकपालाय मङ्गलम्. चरवृन्दवन्द्याय मङ्गलं वरचरनीतिबोधाय मङ्गलम्. चरवृन्दवन्द्याय मङ्गलं वरचरनीतिबोधाय मङ्गलम्. गुरुरूपधाराय गुरुराजिराजाय गुरुरूपधाराय गुरुराजिराजाय परिपूतदेहाय मङ्गलं शिव विश्वैकपालाय मङ्गलम्. श्री विश्वाराध्याय मङ्गलं शिव विश्वैकपालाय